ऋणविमोचन नृसिंहस्तोत्रम् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरद श्रीशं दैत्येश्वरविदारणम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। दुरग्रहैः पीडितानां भक्तानामभयप्रदम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये। अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकम् तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। इति श्रीनृसिंहपुराणे ऋणमोचन श्रीनृसिंहस्तोत्रम् तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। ऋणविमोचन नृसिंहस्तोत्रम् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरद श्रीशं दैत्येश्वरविदारणम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये।
पीडितानां भक्तानामभयप्रदम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकम् तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा इति श्रीनृसिंहपुराणे ऋणमोचन श्रीनृसिंहस्तोत्रम् तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा ऋणविमोचन नृसिंहस्तोत्रम् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरद श्रीशं दैत्येश्वरविदारणम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये दुरग्रहैः पीडितानां भक्तानामभयप्रदम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकम् तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा इति श्रीनृसिंहपुराणे ऋणमोचन श्रीनृसिंहस्तोत्रम् तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं